गणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वर गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः भगवत्याः शारदाम्बिकायाः अशेष कृपया भवत्पितानां विदुषाम् आशीर्वचसा च अस्माकम् अयं कार्यक्रमः अविच्छिन्नतया प्रचलितः अस्ति। अद्य तु 370तमं द्वितीय पर्यायस्य व्याख्यानं चलति। अत्र अस्माभिः सह ये संयुक्ताः सन्ति आचार्याः राजकुमार मिश्र महोदयः, इमे महान्तः कवयः पल्बल हरियाणा संस्कृत विद्यापीठे आदर्श महाविद्यालये इमे कार्यरताः सन्ति। अलंकार शास्त्रे काव्ये च आचार्याणां महती गतिः अस्माभिः संलक्षिता अस्ति। इमे आचार्याणाम् अभिराज राजेन्द्र मिश्र महोदयानां साक्षात् शिष्याः। एतदर्थं तेषाम् उपरि महत् दायित्वं प्रदत्तं यत् अभिराज राजेन्द्र मिश्र महोदयानां काव्यकृतिषु गवेषणाधारा इति विषयम् उररीकृत्य ते 40 निमेषात्मकं व्याख्यानम् उपस्थापयिष्यन्ति। यद् व्याख्यानं तु व्यासश्री ज्ञानदीप व्याख्यानमाला आधारेण संपूर्ण विश्वे प्रसारितं स्यात्। अस्माभिः संयुक्ताः सन्ति विश्वस्य वरिष्ठाः कवयः, भारतायनं विश्वायनं प्रभृति महाकाव्यानां रचयितारः। अस्माकं सर्वेषां गुरवः संस्कृत प्राणाः आचार्याः हरेकृष्ण सरस्वती महोदयाः, ये तु अस्माकं सभापतयः सन्ति। तेषाम् आध्यक्षेण कार्यक्रमं प्रचलति। आचार्यः प्रमोद चंद्र मिश्र वर्याः, इमेपि महान्तः कवयः सारस्वत साधकाः। ते तु कविता माध्यमेन श्लोक माध्यमेन स्वागतं व्याहरिष्यन्ति। प्रायशः बहुषु स्थलेषु झारखण्डतः अस्माकं गतिकृष्ण महोदय, केरलतः डॉक्टर पार्वती, डॉक्टर नारायण महोदयः, पश्चिमबंगतः रूम्पा शोभा प्रमुखाः, दिल्लीतः काकले प्रमुखाः देवव्रत बीरा महोदय अपि समागताः सन्ति। प्रायशः सर्वेषु राज्येषु जनाः अत्र सम्मिलिताः सन्ति। अतः सर्वेषां कृते स्वागतं व्याहृत्य कार्यक्रमम् अग्रे सारयिष्यन्ति अस्माकं वरिष्ठाः संयोजकाः, संस्कृतस्य कृते दत्तप्राणाः रायगंज विश्वविद्यालयस्य आचार्यः प्रशांत कुमार महला महोदयः, दुर्गाशरण रथ महोदयः अपि शृंगेरी तस्मात् युक्ताः सन्ति। अतः अहं सम्प्रार्थये प्रशांत कुमार महला महोदय इदानीं कार्यक्रमम् अग्रे सारयन्तु। बुद्धेश्वर सर अच्छा, वाक्यमेकम् अहम् अत्रैव वक्तुम् इच्छामि। वदन्तु सर। अस्माभिः सार्धम् अद्य ये संयुक्ताः भवन्ति ते अस्मदीयाः व्यासश्री परिवारस्य सर्वे मान्याः सदस्याः। तेभ्यः सर्वेभ्यः अहं कृतज्ञतां विनिवेदयामि। प्रशांत महला महोदयाः सम्प्रति ते स्वागत भाषणं प्रदास्यन्ति। अद्य मया श्रुतं बुद्धेश्वरेण उक्तं यत् जेषां विषये जेषां कृतीनां प्रसंगे आलोचना भवति ते भवन्ति अस्माकं सर्वेषां कल्पद्रुम सदृशाः महाकवयः कल्पतरवः। तत्र अभिराज राजेन्द्र मिश्र महोदयाः, तेषां कृतिषु कीदृशी गवेषणाधारा प्रचलति प्रचलिष्यति इति विषये जे उपस्थापयिष्यन्ति तेपि महान्तः आलंकारिकाः विद्वांसः कवयः तथा पद्मश्री अभिराज राजेन्द्र मिश्र महोदयानां शिष्याः एव
प्रोफेसर राजकुमार मिश्र महोदयाः हरियाणातः ते आगच्छन्ति। भवतु तेभ्यः राजकुमार मिश्र महोदयेभ्यः अहं कृतज्ञतां साधुवादं विनिवेदयामि यत् अद्य ते अस्माकं गुरूणां विषये आधुनिकोत्तर संस्कृत जगतः अविराज राजेन्द्र मिश्र महोदयाः भवन्ति प्रतिष्ठिताः कवयः। ते मनीषिणः, दार्शनिकाः, अलङ्कारिकाः, कवयः, शिक्षाविदः, प्रशासकाः, सुशासकाः भवन्ति। अतः पुनः सर्वोपरि ते सहृदयाः भवन्ति। अपूर्वं यद् वस्तु प्रथयति विना कारण कलां कवि सहृदयाख्यं विजयते सः कविः सः सहृदयः। अभिनवगुप्तस्य तदेव तत्त्वं कवि सहृदयाख्यं विजयते। राजेन्द्र मिश्रः सर्वदा विजयते, अस्माकं सविधे विजयते, अस्माकं समक्षं विजयते, अस्माकं हृदय कंदरे विजयते, अस्माकं मनसि अपि विजयते। एवं प्रकारेण अद्य यत् आलोचना चक्रं निर्धारितं तत् सफलं भवतु, साफल्यमण्डितं भवतु। कनिष्ठाः तरुणाः ये विद्यन्ते तेभ्यः सर्वेभ्यः अहं शुभाकांक्षाः विनिवेदयामि, शुभाशीर्वादं विनिवेदयामि। वरिष्ठाः ये सन्ति तेभ्यः सर्वेभ्यः अहं मम कृतज्ञतां नमो वाकमेव विनिवेद्य विरमामि विस्तरात्। इदं सत्रं व्यासश्री परिवारस्य अयं कार्यक्रमः सर्वतोभावेन सफलः भवतु इति भगवतः श्री जगन्नाथ सविधे प्रार्थनां कृत्वा सम्प्रति अहं मन्दिरस्य अभ्यन्तरमेव प्रविशामि इति कृत्वा कियत्कालं यावत् डिस्कनेक्टेड भविष्यामि, तदनन्तरं पुनः कनेक्टेड एव स्थास्यामि, पुनः आगमिष्यामि। धन्यवादाः, नमस्काराः। प्रशांत प्रारभ्यता। दुर्गा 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 श्री गुरुभ्यो नमः। हरिः ओम्। अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समावर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव वेदत्वात् मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्हतस्तुर्भवनानि विशवाः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रेश्च ते लक्ष्मीश्च पत्न्याः रात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम् इष्णन्नेषाणामुम्म ईशान सर्वलोकम् ईशान। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य अर्वाचीन काव्यधारायां गवेषणा चर्चा अस्मिन् कार्यक्रमे अस्माकं सभापतयः अस्माकं समेषां प्रातस्मरणीयाः गुरवः आचार्याः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः वाग्मिनः न केवलं भारतवर्षे भारतात् बहिरपि लब्धकीर्तयः अस्माकम् आचार्याः अस्य कार्यक्रमस्य सभापतयः आचार्याः हरेकृष्ण सत्पथि महोदयाः येषां वचनं भवन्तः सर्वे श्रुतवन्तः। इदानीं ते श्री जगन्नाथ मन्दिरे प्रवेष्टुकामाः सन्ति इति हेतोः कार्यक्रमस्य आरम्भे तेषां चरणकमलयोः व्यासश्री परिवार पक्षतः तेषां चरणकमलयोः नतिततिः विनिवेदयामि, अपि च अत्र तेषाम् अभिवन्दनं करोमि, स्वागतं करोमि।
पुनश्च भवन्तः जानन्ति अत्र स्वागत वचनार्थं जे अस्माभिः सह संयुक्ताः सन्ति ते अपि अस्माकं समेषां गुरवः आचार्याः साहित्यशास्त्रेषु कृतभूरि परिश्रमः आलङ्कारिकाः न केवलं साहित्यशास्त्रे तेषां योगशास्त्रे अपि महती गतिः वर्तते। तलस्पर्शिनः विद्वांसः तत्र वाग्देवी जस्य जिह्वाग्रे नरिनर्ति सदा मुदा एवं वक्तुं वयं पारयामः यतोहि तेषां स्वागत रीति या वर्तते ते सदैव श्लोकमाध्यमेन कवितामाध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति। ते भवन्ति अस्माकं नमस्याः पूज्याः गुरवः प्रमोदचन्द्र मिश्र महोदयाः। तेषाम् अपि अत्र कार्यक्रमस्य प्रारम्भे स्वागतं करोमि। तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च भवन्तः जानन्ति अस्य कार्यक्रमस्य जे भवन्ति कर्णधाराः जे भवन्ति समन्वयकाः अस्माकं समेषां परिचिताः बुद्धेश्वर षडङ्गिनः ते भवन्ति आशु कवयः प्रसिद्धाः आलङ्कारिकाः छात्राणां कृते दत्तप्राणाः। कथं प्रति रविवासरं कार्यक्रमः प्रचलिष्यति तदर्थं ते सदैव यतमानाः सन्ति। नूतनं विषयं चित्वा छात्राणां सविधे उपस्थापयन्ति। इति हेतुः तेषामपि अस्य कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। भवन्तः यथा श्रुतवन्तः अद्य अस्माकं जे भवन्ति आधारपुरुषाः ते भवन्ति राजकुमार मिश्र महोदयाः। तेषाम् अद्य आलोच्य विषयः वर्तते पद्मश्री अभिराज राजेन्द्र मिश्र कृतिषु गवेषणा धारा। अस्माकम् आधारपुरुषाणां सम्पूर्णा शिक्षा तत्र सम्पूर्णानन्द संस्कृत विश्वविद्यालयात् सञ्जाता। ते प्रथमातः मध्यमातः आरभ्य विद्यावारिधिं यावत् सर्वा शिक्षा तत्र संस्कृत सम्पूर्णानन्द संस्कृत विश्वविद्यालयात् प्राप्तवन्तः। 14 वर्षाणि अध्यापनकार्ये ते नियुक्ताः सन्ति। आदौ ते 2009 तः 2021 पर्यन्तं हरियाणा संस्कृत विद्यापीठे असिस्टेंट प्रोफेसर रूपेण कार्यं कृतवान्। पुनश्च 2021 तः इदानीं यावत् ते एसोसिएट प्रोफेसर रूपेण तत्र कार्यं कुर्वन्ति। एषां 5 पुस्तकानि अपि प्रकाशितानि सन्ति। तेषु पुस्तकेषु भारतभूषणं तत्र द्वितीयं पुस्तकं भवति डयते कथम आकाशे। इदं भवति बालपुस्तकं, बालकानां कृते तत्र कविता वर्तते। पुनश्च अभिज्ञानं भवति अभिनव गज्जलिका संग्रह। पुनश्च संगता अपरम् एकं पुस्तकम्, इदमपि तत्र अभिनव गज्जलिका संग्रह वर्तते। पुनश्च पंचमं पुस्तकं भवति हिंदी भाषया संस्कृत कविता का अभिराज युग। एवं प्रकारेण एतेषां 5 पुस्तकानि प्रकाशितानि सन्ति। पुनश्च इमे बहुभिः पुरस्कारैः पुरस्कृताः सन्ति। साहित्य अकादेमी पुरस्कारेण पुरस्कृताः सन्ति। युवा साहित्य अकादेमी युवा पुरस्कारेण सह इमे पुरस्कृताः सन्ति। साहित्य अकादेमी बाल साहित्य पुरस्कारेण पुरस्कृताः सन्ति। विशेष पुरस्कारेण पुरस्कृताः सन्ति। अपि च उत्तराखंड संस्कृत अकादेमी अखिल भारतीय लघु नाटक लेखनार्थम् इमे पुरस्कृताः सन्ति। अहो भाग्यम् अद्य अस्माकं ते अद्य अस्माभिः सह संयोजिताः सन्ति। तेषाम् आलोच्य विषयः भवन्तः श्रुतवन्तः पद्मश्री अभिराज राजेन्द्र मिश्र कृतिषु गवेषणाधारा। यतोहि इमे भवन्ति राजेन्द्र मिश्र महोदयानां साक्षात् शिष्याः इति हेतोः तेषां मुखारविन्दात् वयं बहु किमपि ज्ञातुं पारयाम, श्रोतुं पारयाम अभिराज राजेन्द्र मिश्रस्य विषये। तर्हि सर्वे आगच्छन्तु। अहं व्यासश्री परिवार पक्षतः तेषां राजकुमार मिश्र महोदयानाम् अभिवन्दनं करोमि, स्वागतं विदधामि। पुनश्च इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण ते स्वागतं करिष्यन्ति। आचार्याः। चतुर्मुख मुखं भोज वनहंस वधुर्मम
मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य ओडिशा राज्यस्य राउरकेला स्थितस्य व्यासश्री ज्ञानदीप व्याख्यानमालायाः द्वितीय भागस्य अर्वाचीन काव्य विचार प्रसंगे अत्र 73तमः भागः। अस्मिन् अंशे उपस्थितानां सर्वेषां विदुषां वयं स्वागतं कुर्मः। आदौ अस्माकं ये अध्यक्षपादाः सभापति महोदयाः परमवन्दनीयाः विश्वविख्यातः वाग्मिनः हरे कृष्ण शतपथि महाभागाः येषां कंठतः किमपि श्रोतुं समग्र विश्वस्य संस्कृत विद्वांसः सर्वदा उत्कंठिताः अपरे सर्वे उद्ग्रीवाः एवं भूतानां विद्वत्प्रवराणां वाग्मिशेखराणां स्वागतं कया भाषया वक्तव्यम् एतदेव वयं जानीमः। सम्प्रति भगवतः श्री जगन्नाथस्य मन्दिरे प्रवेष्टुकामाः इमे आचार्याः ततः पूर्वं अस्माकं कृते सुमधुरां वचनसुधाधारां उपस्थापितवन्तः। तादृशानां विद्वत्प्रवराणां वयम् अत्र स्वागतं कुर्मः येषां वचनं सर्वदा पत्रिकासु प्रथमं स्थानं मण्डयति। अद्य तु भवन्तः जानन्ति श्री जगन्नाथ समस्त चेतनार प्रतीक इत्याख्यः संवादः तेषाम् एव मुखतः निर्गलितः। स एव समाजपत्रिकायां प्रथमपृष्ठा मण्डनं कुरुते। तादृशाः विद्वत्प्रवराः सम्प्रति भगवतः श्री जगन्नाथस्य मन्दिरे सन्ति। अतः तेषां वयं स्वागतं कुर्मः। श्री जगन्नाथ भक्तानां प्रज्ञानां सुविपस्थितां सादरं स्वागतं कुर्वे श्री हरे कृष्ण धीमताम् एवं भूतानां विद्वद्वराणाम् आचार्य प्रवराणाम् अस्माकं सभापति महोदयानां वयं आदौ स्वागतं कुर्मः। जानन्ति भवन्तः अद्य या वेदवाणी भवद्भिः श्रुता कार्यस्य प्रारम्भे दुर्गाशरण रथ महोदयानां तेषामपि वयं स्वागतं कुर्मः। श्री दुर्गा शरणाख्यानां रथानां वेद धीमतां सश्रद्धं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे वयं तेषां स्वागतं कुर्मः। पुनश्च अद्य आधार पुरुषाः सन्ति राजकुमार मिश्र महाभागाः। ते पद्मश्री अभिराज राजेन्द्र मिश्र कृतिषु गवेषणा इति विषये अस्मान् उद्बोधयिष्यन्ति। ते तु साक्षात् शिष्याः तेषां पद्मश्री अभिराज राजेन्द्र मिश्राणां। येषां अभिराज राजेन्द्र मिश्राणां नाम श्रवणमात्रेण अस्माकं हृदये अपूर्वः कश्चित् उल्लासमायाति। मम बाल्यकाले एवं भूतः प्रथम अध्यापकत्व समये एते दृश्याः कदाचित् एकस्यां कविगोष्ठ्यां तेषां गंभीर कंठतः यदा वचनम् अस्माभिः श्रुतम् अस्माभिः ज्ञातं साक्षात् सरस्वती एव समायाति। तादृशानां विद्वद्वराणां कंठतः एकं गीतं मया श्रुतम् अद्यापि तत् गीतम् आयाति मनसि। महामाये कोनु भक्तु महिमानं महामाये कोनु भणतु महिमानं अभयं वितरसि कर कमलाभ्यां नयनाभ्यां वरदानं महामाये कोनु भक्तु महिमानम्। एवं भूतायाः कवितायाः जे स्रष्टारः परमवन्दनीयाः विश्वविख्याताः प्रवराः पद्मश्री अभिराज राजेन्द्र मिश्र महोदयाः तेषां कृतिषु गवेषणाधारा इति विषय जेतावत् अस्मान् उद्बोधयिष्यन्ति ते भवन्ति राजकुमार मिश्र महोदयाः। अतः तेषां वयं स्वागतं कुर्मः। आधार पुरुषाणां मिश्र राजकुमाराणां
तत्त्वज्ञानां सुमेधसां सश्रद्धं स्वागतं कुर्वे व्यासपीठे सुधीनुते एवं भूते व्यासश्री पीठे वयं तेषां आधार पुरुषाणां स्वागतम् अहं तु उत्सुकः भवामि तेषां विषये श्रोतुम् एतदर्थं शीघ्रतया एवं मम कार्यं समाप्नोमि। संयोजक महोदयाः अस्माकं सन्ति श्रीमन्तः प्रशांत कुमार महोदयाः रायगंजतः संयुक्ताः सन्ति श्री प्रशांतानां रायगंज निवासिनां सादरं स्वागतं कुर्वे योजकानां विपस्थितां। पुनश्च अस्माकं समन्वयकवर्याः बुद्धेश्वर षडङ्गिनः एतेषां विषये किं वा वदिष्यामः सर्वदा नवीनां कार्यधाराम् एते संयोजयन्ति। वयं विमुग्धाः उत्कण्ठिताः आश्चर्यान्विताः कथं ते समग्रं भारतवर्षम् अभिव्याप्य एवं विद्वत् प्रवरान् आनयन्ति जे अस्मान् प्रतिरविवासम् उल्लासयन्ति। अतः तेषां वयं स्वागतं कुर्मः। नवीना कार्यधारा यच्चेष्टया कुरुते पदम् नवीना कार्यधारा यच्चेष्टया कुरुते पदम् सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। तेषां बुद्धेश्वर षडङ्गिनां वयं स्वागतं कुर्मः। पुनश्च पश्यामः समग्र भारतवर्षस्य मूर्धन्याः अद्य संयुक्ताः सन्ति पद्मश्री अभिराज राजेन्द्र मिश्राणां विषये श्रोतुं तेषां बुधवराणां वयमपि स्वागतं कुर्मः। जेषां बुधानां प्रतिभाधराणां समागमात्मञ्जुमयी सभानः जेषां बुधानां प्रतिभाधराणां समागमन्मञ्जुमयी सभानः सुस्वागतं स्वागतमत्र तेषां प्रज्ञाप्रभामण्डलमण्डितानाम् एवं भूतानां सर्वेषां सदस्यानां वयं स्वागतं सुस्वागतं कुर्मः। नाहं अधिकं कालक्षेपं वाञ्छामि। जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः वयं धन्याचार्याः भवतां स्वागतवचनेन अत्र जे सर्वे उपस्थिताः सन्ति ते मुग्धाः भवन्ति इति हेतुः व्यासश्री परिवारपक्षतः पुनः एकवारं भवतां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अद्य अस्माकम् आलोच्य विषयः पद्मश्री अभिराज राजेन्द्र मिश्र कृतिस्य गवेषणाधारा। एतदर्थं जे अस्माभिः सह सन्नद्धाः सन्ति ते भवन्ति राजकुमार मिश्र महोदयाः जे भवन्ति अभिराज राजेन्द्र मिश्र महोदयानां साक्षात् शिष्यः। तर्हि अत्र सर्वे उत्सुकाः सन्ति। अस्माकं भारत वर्षस्य बहवः विद्वांसः अस्माभिः सह संयोजिताः सन्ति। अत्र यथा अस्माकम् आचार्याः उक्तवन्तः समग्र भारतवर्षतः बहवः विद्वांसः यथा अत्र अहं पश्यामि तत्र सोमनाथ दास महोदयाः सन्ति तिरुपतितः, सुनेली देई महोदयाः सन्ति गंगाधर मेहर विश्वविद्यालयतः, पुनश्च गतिकृष्ण पाणिग्राही महोदयाः सन्ति झारखण्डतः, तत्र नारायण नम्बोदरी महोदयाः सन्ति केरलतः, अपि च बहवः रुणिमा शर्मा भवन्ति आसामतः। एतदतिरिक्तं मम बहवः शोधछात्राः अत्र संयोजिताः सन्ति। पश्चिमबङ्गतः बहवः मार्गदर्शकाः अपि संयोजिताः सन्ति। तर्हि सर्वे आगच्छन्तु। इदानीं वयं शृण्मः अस्माकम् आलोच्य विषयं जे अत्र उपस्थापयिष्यन्ति राजकुमार मिश्र महोदयः आचार्यः। सर्वेभ्यो नमो नमः। मम रवः गच्छति? श्रूयते श्रूयते वदन्तु। गंगा तरंग रमणीय जटा कलापं गौरी निरंतर विभूषित वाम भागम नारायण अपहारम वाराणसी पुरपतिं भज विश्वनाथम्। अस्यां व्यासश्री परिवार प्रायोजितायाम् अर्वाचीन काव्य व्याख्यानमालायां त्रिसप्ततितमायां व्याख्यानमालायां ये अत्र सभापतयः वर्तन्ते। अस्याः व्याख्यानमालायाः देशस्य अत्यन्तं विश्रुताः विद्वांसः
अत्यन्तं प्रखराः विद्वांसः कुशलाः प्रशासकाः सद्व्यवहार निपुणाः ख्याताः कवयः सर्वशास्त्र विशारदाः मधुरभाषिणः वाग्मिनश्च हरे कृष्ण सत्पति महाभागाः तथा च अपना विधायकाः येत्र काव्यमयेन अस्माकं सर्वेषां स्वागतं कृतवन्तः वर्तन्ते। अत्यन्तं विख्याताः कवयः अत्यन्तं प्रथिताः विद्वांसः प्रमोद चंद्र कृष्ण महाभागाः एवमेव अस्याः कार्यशाला अस्याः व्याख्यानमालायाः ये समन्वयकाः वर्तन्ते महाकवयः कुशलाः समीक्षकाः साहित्यशास्त्र विशारदाः अस्माकं मित्रमणयः षडङ्गी महाभागाः एवमेव अस्याः व्याख्यानमालायाः ये संयोजकाः वर्तन्ते युवानः आचार्याः प्रशांत कुमार महला महाभागाः तथा च ये अत्र समवेताः अनुसन्धातारः ये च अविराज साहित्य समुत्सुकाः वर्तन्ते तेषां सर्वेषां हृदयेन अहं यथायथं स्वागतं करोमि। अभिराजस्य विषये किञ्चित् मया अत्र वक्तव्यं वर्तते तदीयं साहित्यम् अवलम्ब्य विषयस्तु निर्धारितः वर्तते विराज राजेन्द्र मिश्र कृतिषु गवेषणाधारा। इदानीं अर्वाचीन संस्कृत साहित्यस्य स्वर्णयुगम् अथवा समृद्धिकालः प्रवर्तते। अस्मिन् कालावधौ यावती साहित्य समृद्धि समजनी तावती साहित्य समृद्धि कदाचित् पूर्वं न समजनी। इदानीम् अनेके कवयः संस्कृत वाटिकाम् इमां स्वमेधया स्वकवितया विविध विधया वर्धयन्तः वर्तन्ते। ते कविषु अभिराजस्य नाम अत्यन्तं प्रथते। अस्माकं काव्यशास्त्रे ध्वन्यालोककारेण आनन्दवर्धनाचार्येण प्रोक्तमासीत् यत् अस्मिन् कवि परंपरा वाहिनी काव्य संसारे द्वित्राः पंचशाः वा महाकवयः गण्यन्ते। सर्वस्मिन् अपि काले द्वित्राः पंचशाः एव महाकवयः अत्यन्तम् आदरभाजः तथा च लोकं प्रीणाः आचार्याश्च भवन्ति। यद्यपि बहवः कवयः भवन्ति तथापि पंचशाः द्वित्राः पंचशाः एव अत्यन्तं तेषु प्रथन्ते। इदानीं यत् वाङ्मयं रच्यमानं वर्तते तद् बहुभिः रच्यमानं वर्तते किन्तु द्वित्राः पंचशाः एव कवयः अत्यन्तं प्रथन्ते। तेषु अभिराजस्य नाम तावत् सर्वोपरि वर्तते। कथितं वर्तते प्रत्येकं कवौ कश्चित् गुणविशेषो भवति। तद् गुणविशेषेणैव सः काव्यं रचयति। तस्य सीमा तेन गुणेन एव निर्धारिता भवति। तस्य वैशिष्ट्यमपि भवति। पूर्वमपि कथितमासीत् यत् उपमा कालिदासस्य भारवेरर्थ गौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः इति सर्वोऽपि कविः स्वस्य गुणेनैव प्रथते। अभिराजोऽपि स्वयमेव स्वकविता गुणं मुखरयति किन्तु सः वदति या अस्माकं दैवी वाग् वर्तते तां दैवीं सह वाग्वधूटी रूपेण चित्रयति। तर्हि अस्याः वाग्वधूत्याः कं गुणं धारयति। सः वदति प्रागल कास्यपोस्याः प्रणति परिमितो बच्चुलालोऽपि मानः रोषः कान्तो रमायाः निभृत स्मित चटुल कथा भास्करो वल्लभोऽङ्कः रोषः कान्तो रमायाः निभृत रस कथा दीक्षित पुष्पा लावण्यं चाभिराजो जयति नवनवा संस्कृता वाग्वधूति।
संस्कृताख्या या वाग्वधूति वर्तते, संस्कृत वाग्वधूति या वर्तते, वाग्वधूत्याः प्रागल्भ्यं काश्यपः कविः वर्तते, अर्थात् सनातनः कविः देवाप्रसाद द्विवेदी वर्तते। तथा च प्रणति मानः बच्चूलाल अवस्थी वर्तते। कारुण्यं श्रीनिवासः वाग्वधूत्याः आचार्यः श्रीनिवास रथमहाभागः कारुण्यं वर्तते। एवमेव स्मितचटुल कथा भास्करः भास्कराचार्यः स्मितचटुल कथा वर्तते। एवं राधा त्रिपाठी वल्लभोंकः राधा वल्लभ त्रिपाठी वर्यः अंकः वर्तते। अंकः अर्थात क्रोडः वर्तते अस्याः वाग्वधूत्याः। पुनश्च रोसः कांतो रमायाः रमाकांत शुक्लः वर्तते रोसः। यतो हि भारतीयतायाः स्वरः यावान् मुखरः वर्तते रमाकांत शुक्लस्य तावान् न कस्यचित्। तो रोसः कांतो रमायाः निभृत रस कथा दीक्षित व्यूढ़ पुष्पा रस प्रतनने दीक्षित पुष्पित महोदयानां स्थानम अत्यंतम एव वरीवर्ति। पुनश्च अभिराजः कम गुणं धारयति संस्कृत कविता वाग्वधूत्याः लावण्यं चाभिराजो जयति नवनवा संस्कृता वाग्वधूति। एवं भूता या वाग्वधूति वर्तते तस्या वाग्वधूत्याः लावण्यं अभिराज राजेन्द्र मिश्रः वर्तते। इति कथनेन आयाति ध्वनि काव्यस्य यतो हि ध्वनि कीदृशः वर्तते, ध्वनि लवणा लावण्य प्रख्या वर्तते। लवणा प्रख्या तावत् ध्वनि भवति। ललनायाः यत् लावण्यं वर्तते तत्र प्रख्यता वर्तते अभिराज राजेन्द्र मिश्रस्य। एवं ध्वनिसम्मतः अयम् आचार्यः वर्तते। पुनश्च स्वकाव्य विषये अभिराज राजेन्द्र मिश्रः वदति वैदग्धिं तनुते सनातन कविर लोक व्यथां रथः प्राचार्यस्य च बच्चूलाल उभयं सौशव्यं कवि भास्करः सबलतां कुशलात्ययं माधुर्यं सुकुमारतां पुनरहो युङ्क्ते भिराजी सुतः। राजेन्द्र मिश्रस्य कवितायाः विशेषः गुणः वर्तते, स गुणः वर्तते पुनश्च सुकुमारता। एवं विधस्य महाकवेः विषये अत्र मया किञ्चित् वक्तव्यं वर्तते। एतेषां महाभागानां विषये मया किं किं प्रोच्येत, यतो हि सर्वासु विधासु इदानीन्तन यावत् प्रचलितासु विधासु अयं कविः साधिकारं रचयति। काव्यशास्त्रं वा स्यात्, छन्दशास्त्रं वा स्यात्, छन्दविषयकमपि तदीयः ग्रन्थः वर्तते, अभिराजस्य वर्तते ग्रन्थः छन्दविषयकमपि। पुनश्च काव्यशास्त्रमपि तस्य ग्रन्थः वर्तते राजयशोभूषणम्। छन्दशास्त्रविषये वर्तते तस्य ग्रन्थस्य छन्दोभिराजीयम्। एवमेव महाकाव्यद्वयं वर्तते तदीयं जानकी जीवनं पुनश्च वामनावतरणम्। एतद् विशालं काव्यं वर्तते। पुनश्च खण्डकाव्य बहूनि खण्डकाव्यानि तदीयानि वर्तन्ते। दूतकाव्यमपि वर्तते गाङ्गदूतम् इति नाम्ना। पुनश्च गीतकाव्यं वर्तते, गलज्जलिका काव्यं वर्तते। गलज्जलिका काव्यानि तदीयानि बहूनि सन्ति। हविर्धानी, वारिपर्णी एवं मत्तवारिणी एवं विधानि बहूनि गलज्जलिका काव्यानि वर्तन्ते। नाटकेऽपि तेषाम् अव्याहत गतिः वर्तते। कथा साहित्येऽपि तेषाम् अव्याहत गतिः वर्तते। इक्षुगन्धा, राङ्गडा, चित्रपर्णी एवं भूताः अन्येऽपि अनेके ग्रन्थाः वर्तन्ते। उपन्यासोऽपि वर्तते। उपन्यास विधामपि अभिराज राजेन्द्र मिश्र वर्याः आश्रयन्ति। एवमेव न के इमाः या विधा वर्तन्ते तास्तु अतीव प्रचलिताः प्रथिताश्च विधाः वर्तन्ते। नवीनासु विधासुपि तेषां रचना संसारः वर्तते। व्यापकः रचना संसारः तदीयः वर्तते। लोकविधा अभिराज राजेन्द्र मिश्र वर्याणां जन्म भवन्तः जानन्ति यत् उत्तर प्रदेशस्य जौनपुर जनपदे
तत्र द्रोणीपुर ग्रामे अभवत्। अयं हि ग्रामः स्कन्दिका तटे वर्तते। तत्र हि उत्तरप्रदेशस्य याः लोकविधाः वर्तन्ते गीतस्य, यथा कजरी वर्तते, चैत्रकं वर्तते, फाल्गुनिकं वर्तते, तासु विधासु अयं सम्यक्तया काव्यं रचयति। उदाहरणम् अहं प्रस्तोष्यामि। तत्र कीदृशी संवेदना वर्तते, कीदृशः तथ्यप्रकारः आश्रितः वर्तते, सर्वमपि यथामति अहं प्रपञ्चयिष्यामि। एवमेव हिंदी भाषायाः यावत्यः विधाः वर्तन्ते अत्यन्तं प्रचलिताः, ताः सर्वापि अयं महाकविः साफल्येन आश्रयति। यथा चैत्रकं यथा वर्तते सवैया। सवैया इत्यस्य नाम कविः स्वयमेव करोति, सपादिका इति। घनाक्षरी अत्यन्तं प्रथिता विधा वर्तते। इदानीन्तनाः अपि ये हिंदी कवयः वर्तन्ते ते आश्रयन्ति। कविगोष्ठीषु इमामेव विधाम् अवलम्ब्य रचयन्ति प्रायेण। घनाक्षरी इत्यस्य नाम घनाक्षरिका इति करोति। एवमेव दोहा, पुनश्च सोरठा। दोहा इत्यस्य दोधकं नामकरणं विधत्ते। पुनश्च सोरठा इत्यस्य सौराष्ट्रम् इति नाम सः निर्धारयति। बरवै इत्यस्य संस्कृतीकरणं वर्तते वरवृत्तम्। पुनश्च छप्पय इत्यस्य नाम वर्तते षट्पदम्, यतोहि अत्र षट्पदानि भवन्ति। छन्दोन्तरे तावत् चत्वारः पादाः, चत्वारः चरणाः, किन्तु छप्पय मध्ये षट्पदानि भवन्ति। एवमेव कुण्डलिया इति विधायाः नामकरणम् अयं कविः करोति। कुण्डलिका एतस्यापि उदाहरणं यथा समयम् अहं प्रस्तोष्यामि। तर्हि एवं बहुविधायाम् अयं सुकविः रचनां करोति। रचनायां सर्वे गुणाः एतेषां सममेव समापतन्ति। एतदीये काव्ये विडम्बनायाः संसारः अत्यन्तं सुंदर रूपेण प्रतिभाति। यथा वर्तते विडम्बना संसारम् अहं दर्शयामि एतेषां कवितायां। कवि वदति, म्रियते मधुभासी कीरो मंतपंजरे क्षुच्छामः पितृपक्षे ननु भोज्यन्ते ध्वंसः तीन्नु विलक्षणम्। कोऽपि जनः तादृशः वर्तते यो हि पालयति कीरम् अर्थात् सुकम्, पंजरे सुकं कृत्वा सः पालयति, किन्तु तं सुकं क्षुच्छाममेव स्थापयति। पुनश्च पितृपक्षे समायाते सति ये ध्वंसा वर्तन्ते, ये काकाः वर्तन्ते, तान् विविधैः पदार्थैः भोजयति। तर्हि गृहे तु क्षुच्छाम एवं म्रियते सुखः, किन्तु ध्वंसाः तावत् इदानीं सत्क्रियन्ते सदन्नेन। एतद् दृश्यं विलोक्य कवेः मनः अत्यन्तं दुःखितं जायते। तर्हि स रचना संसारम् इत्थं रचयति। म्रियते मृदुभासी कीरो हन्त पंजरे क्षुच्छामः पितृपक्षे ननु भोज्यन्ते ध्वंसाः किन्नु विलक्षणम्। एवमेव यदा कोऽपि पठितोऽपि जनः अशिक्षितः इव आचरति, तद्दृष्ट्वा कविः प्रतीकमाध्यमेन सुखरूपेण प्रतीकमाध्यमेन कविः स्वकीयां पीडां निरूपयति। स वदति, भास्यतेऽस्मिन् वसन्ते सुखे नाप्यहो, भास्यतेऽस्मिन् वसन्ते सुखे नाप्यहो, काचिदन्यैव भाषा न जाने कथम्, भास्यतेऽस्मिन् वसन्ते सुखे नाप्यहो, काचिदन्यैव भाषा न जाने कथम्। सुखेन
अस्मिन् वसन्ते काचिदन्यैव भाषा भाष्यते न जाने कथम्। अत्र भवन्तः पश्यन्तु, तादृशः वर्तते यः सम्यक् विपरीतरूपेण स्वशिक्षा विपरीतरूपेण कार्यं विधत्ते तं विलोक्य कविः अन्योक्तिमाध्यमेन स्वकीयम् उद्गारं प्रकटयति। एवमेव कविः लोकोक्तिमपि संस्कृते ग्रथनाति, संस्कृतस्य काव्ये ग्रथनाति लोकोक्तिम् अर्थात् मुहावरा। तो कवि किं वदति? दीपिकाधस्तलम्, तावत् एका लोकोक्ति वर्तते, दीपक तले अधेरा। हिंदी भाषायाम् इयं लोकोक्ति अत्यन्तं प्रचते, कदाचित् भवन्तः श्रुतवन्तः स्युः, दीपक तले अधेरा। तावत् लोकोक्तिं संस्कृते प्रयुङ्क्ते अयं कविः। दीपिकाधस्तलं तैमिरं श्रूयते, दीपिकाधस्तलं तैमिरं श्रूयते, तच्च दृष्टान्तभूतं न किं भारतं, तच्च दृष्टान्तभूतं न किं भारतम्। एवमेव एका अन्यापि तावत् लोकोक्तिः अत्र अनेन कविना आश्रिता वर्तते। भैंस के आगे बीन बजाना, भैंस के आगे बीन बजाना अर्थात यह पात्रं न भवति तस्य पार्श्वे स्वकीयायाः अर्हतायाः स्वकीयस्य वा गुणस्य प्रदर्शनं न कर्तव्यं कथमपि। तर्हि अभिराजो वक्ति समक्षं निर्गुणानां भो गुण प्रस्तावनाभि किम, समक्षं निर्गुणानां भो, समक्षं निर्गुणानां भो गुण प्रस्तावनाभि किम, ततस्तैरिव वधूनाम् अग्रतो गत्वा न संगेयम्। संगेयम् इत्यत्र यत् प्रत्ययः वर्तते समुपसर्गपूर्वकम्। समक्षं निर्गुणानां भो गुण प्रस्तावनाभि किम, ततः सैरिव वधूनाम् अग्रतो गत्वा न संगेयम्। एवं प्रकारेण लोकोक्तिं सह सम्यक् रूपेण आश्रयति। अत्र अभिराज कवितायाम्, अभिराजस्य कथायाम्, अभिराजस्य महाकाव्ये सर्वत्र लोक प्रचलितायाः उक्तेः आश्रयः कृतः वर्तते। किमर्थम् आश्रयः कृतः वर्तते? कविना यत् अयं यः अर्थः वर्तते स अर्थः अत्यन्तं स्पष्टतया लोकेन ज्ञायेत। एतदर्थं लोकोक्ति माध्यमः कविना स्वीकृतः वर्तते। तो सर्वत्र महाकाव्यं वा स्यात्, खंडकाव्यं वा स्यात्, गलज्जलिका काव्यं स्यात्, पुनश्च कथा साहित्यं वा तदीयं स्यात्, बहुत्र लघु लोकोक्ति ही आश्रिता वर्तते महाकविना अभिराज राजेंद्र मिश्र वर्येण। एवमेव अभिराज राजेंद्र मिश्र वर्याणां काव्यं यद् वर्तते तत् मंत्रात्मकमपि काव्यं वर्तते। अभिराज राजेंद्र मिश्र वर्याणां काव्यं मंत्रात्मक रूपेण अस्मान् सर्वान् तावत् उपदिशति। तत्र द्वित्रीणि निदर्शनानि अहं प्रकटयामि। यथा वर्तते पंजरः पंजरस्त्वेव दुःखास्पदम्, पंजरः पंजरस्त्वेव दुःखास्पदम्, आयसो वा भवेत् कांचनो वा भवेत्, पंजरः पंजरस्त्वेव दुःखास्पदम्, आयसो वा भवेत् कांचनो वा भवेत्। पंजरः लौहस्य निर्मितिः भवति, लौहस्य निर्मितिः भवति पंजरः। पंजरः सदैव पंजरः एव भवति, दुःखास्पदं दुःखस्य हेतुरेव भवति, ततः सुखं न भवति, तस्मिन् यः याति स दुःखमेव अनुभवति। अतः पंजरः सदैव दुःखास्पदमेव भवति। आयसो वा भवेत्, लोहस्य पंजरः भवेत् अथवा स्वर्णस्य पंजरः भवेत्,
पंजरस्तु दुःखजनकः एव वर्तते। अर्थात कोऽपि जनः पठितो वा स्यात् अपठितो वा स्यात् ग्रामस्य वा स्यात् नगरस्य वा स्यात् यदि नीचः वर्तते दुर्जनो वा वर्तते तर्हि दुर्जनः सदैव दुःखदायकः एव भवति। एवं प्रकारेण कवि स्वकथ्यं प्रकारान्तरेण स्पष्टयति। कदाचित् अभिधया वृत्त्या प्रतिपादयति, कदाचित् प्रतीकम् अवलम्ब्य प्रतिपादयति, किन्तु यथा अवसरो भवति तथा स प्रतिपादयति। एवं प्रकारेण पठित्वा ग्रन्थजातं शिक्षितं केवलमिदं सत्यं परोपकारः पुण्याय पापाय परिपीडनम् इति यत् कथनम् अत्यन्तं प्रचलितं वर्तते, तत् कथनं स्वकीयया कवितया प्रकारान्तरेण प्रकाशयति। आशयः तदेव वर्तते, किन्तु कथ्ये तावत् कीदृशी शैली अवलम्बिता वर्तते भवन्तः आस्वादयन्तु। पठित्वा ग्रन्थजातं शिक्षितं केवलमिदं सत्यं, पठित्वा ग्रन्थजातं शिक्षितं केवलमिदं सत्यं, जगति कस्यापि नोत्पादय निजाचरणैरिह क्लेशम्। पठित्वा ग्रन्थजातं शिक्षितं केवलमिदं सत्यं, जगति कस्यापि नोत्पादय निजाचरणैरिह क्लेशम्। अभिराजः स्वकीयम् अर्थं विविधशैल्या प्रकाशयति। सामान्यमपि यत् कथनं वर्तते तत् कथनं काव्यस्य गुणेन संयुक्तं भूत्वा अत्यन्तं तावत् महिमयुतं भवति एतेषां काव्ये। एवमेव मंत्रात्मकः अन्योपि उपदेशः तदीये काव्ये मिलति। यथा जनो दूयते येन दैन्यं तदेकम्। केन प्रकारेण जनः तावत् सुखी भवितुम् अर्हति, केन प्रकारेण जनः दुःखी भवति इति कवि स्वयमेव निर्धारयति। एकम् एकं वस्तु चित्वा सः निर्धारयति यत् इदं यद् वस्तु वर्तते एकं तत् सुखकारकं वर्तते तद्वा दुःखकारकं भवति इति कवि तावत् संग्रहं करोति। यत् सुखदायकं भवति तद् भवन्तः चिन्वन्तु, यत् दुःखदायकं वर्तते लोक यशोघातकं वर्तते तद् भवन्तः दूरीकुर्वन्तु इति काव्यकारः स्वयमेव तद् वस्तु चित्वा कवितया प्रकाशयति। जनो दूयते येन दैन्यं तदेकम्, जनो दूयते येन दैन्यं तदेकम्, मनो मोदते येन सौख्यं तदेकम्। जनः येन दूयते तत् एकं दैन्यमेव वर्तते। दीनतया एव जनः दूयते। जनः येन मोदते तत् केवलं सौख्यम् एव वर्तते। सुखेनैव जनः मोदते। सभायामहो कोविदैरन्वितायां, जनो लज्जते येन मौढ्यं तदेकम्। सभायामहो कोविदैरन्वितायां, जनो लज्जते येन मौढ्यं तदेकम्। कोविदैः अन्वितायां सभायां जेन जनः लज्जते तद् मौढ्यमेव एकं वर्तते। अर्थात मौढ्यमेव एकं तादृशं वर्तते येन जनः सभायां लज्जते। पंडितैः अलंकृतायां सभायां जनः लज्जते। पुनश्च हरिश्चंद्रः जनो अद्यापि भवितुम् अर्हति। केन कारणेन भवितुम् अर्हति इति कविः स्वयं वक्ति। हरिश्चंद्रताम् आप्तुम् अद्यापि लोके समर्थो नरो येन सत्यं तदेकम्। सत्येन एव एकेन सत्येन एव जनः अद्यापि हरिश्चंद्रताम् आप्तुं समर्थो वर्तते। एवं प्रकारेण तावत्
विविधानि रहस्यानि इदानीं सः प्रकटयति। एवं उदात्तमपि चिन्तनं वर्तते, विविधं चिन्तनं यथा स्थिति तेषां काव्ये विविधं चिन्तनं जायते। चिन्तनस्य अनेकानि रूपाणि तत्र दृश्यन्ते। देहि यस्मै धनं दीनबन्धो मितं तं वदान्यं विदेहीति सम्प्रार्थे। कवि प्रार्थयति देहि यस्मै धनं दीनबन्धो मितं तं वदान्यं विदेहीति सम्प्रार्थे। देहि यस्मै यशो दिग्दिगन्ताश्रितं तं निरीहं और देहि यस्मै त्वं सभारंजनम, देहि यस्मै कवित्वं सभारंजनम तम सुकंठम विदेहीति सम्प्रार्थे। अर्थात यस्मै भगवत्या सरस्वत्या कविता गुणः प्रदत्तः वर्तते तस्मै सुकंठतापि देया। यदि तस्मिन् सुकंठता नास्ति तर्हि काव्यस्य गुणः सम्यक् प्रकारेण लोकेषु न प्रचलति न प्रसरति। अतः यः कवि वर्तते स सुकंठः स्यात् तर्हि सम्यक् रूपेण तस्य काव्यस्य प्रसृतिः भवितुमर्हति। देहि यस्मै कवित्वं सभारंजनं तं सुकंठं विदेहीति सम्प्रार्थे। एवं विधाः गुणाः अभिराजस्य काव्ये तावत् प्रतिपदं द्रष्टुं शक्यन्ते। एवमेव अभिराजस्य कवितायां जनवादी गुणः वर्तते। जनवादिन्यः कविताः अनेकाः वर्तन्ते। यथा बुभुक्षुं कच्चरादन्विष्य किञ्चित् पूतिगन्धम् अखाद्यं भक्ष्यन्तं प्रेक्षसव्रीडोऽहमभवम्। अत्र पश्यन्तु भवन्तः, प्राक्तनाः कवयः यत्र कालधर्म प्रभावेण स्तोत्र काव्ये प्रशंसा काव्ये यदा पूर्वं अधिकांशतः तावत् यत्न लग्ना भवन्ति स्म, तत्र इदानीम् अभिराजः लोकस्य यथार्थ पीडां, लोकस्य यथार्थ समस्यां स्वकाव्ये वर्णयति। इत्यत्रापि संस्कृतः लोकान्तिकं तावत् वर्तते, अत्यन्तं लोकेन संयुक्तं वर्तते। यद् यद् लोके इदानीं घटितं भवति तत् तत् सर्वमपि कवि चित्रयति। एवं नास्ति यत् लोकस्य दशा अन्या वर्तते, कवितायाः दशा अन्या वर्तते। लोके यादृशी स्थितिः वर्तते, कवितायां तादृशी स्थितिः नास्ति। एवं नास्ति, कवि सम्यक् रूपेण यादृशी घटना लोके घटते, यादृशं चित्रं लोकस्य वर्तते, तादृशीमेव घटनां तादृशं वा चित्रम् एव सः कविः उपस्थापयति। अर्थात् लोकेन कियत् सम्बद्धम् अस्माकं संस्कृत काव्यं वर्तते, अभिराजस्य कवितायाम् एतत् सर्वं द्रष्टुं शक्यते अस्माभिः। बुभुक्षुं कच्छरादन्विष्य किञ्चित् पूतिगन्धम्। क्षुत्क्षाम व्याकुलः कश्चित् बालः तावत् कच्चरात् पूतिगन्धम् अखाद्यं भक्षयति। दुर्गन्धयुक्तं किञ्चित् तावत् अन्न जातं सः अन्विष्य तावत् खादति। तर्हि तादृशं बालकं विलोक्य कविः मनः किं चिन्तयति तस्य चित्रणं कृतं वर्तते। बुभुक्षुं कच्चरादन्विष्य किञ्चित् पूतिगन्धम् अखाद्यं भक्षयन्तं प्रेक्षसव्रीडोऽहमभवम्। कविः तावत् व्रीडायुक्तो भवति तदा यदा सः कच्चरात् अन्विष्य पूतिगन्धम् अन्नम् अखाद्यम् अन्नं भक्षयन्तं बालकं पश्यति। तर्हि कविमस्तकः तावत् नतो भवति। पुनश्च कवि तावत् शिक्षा व्यवस्थां धर्मोद्योगमपि सम्यक् रूपेण तावत् निन्दति,
किं कथयति अर्थात सा शिक्षैव का वर्तते यस्याः ग्रहणे स्वकीयस्य भावना परकीयस्य भावना जायते। तो केयं शिक्षा को धर्मः कीदृशमिदं नु बन्धुत्वं स्वस्वपि येन सुजनाः कल्पन्ते यूयं यूयं वयं वयं। जनाः शिक्षां गृहीत्वापि धर्मोपदेशं लब्ध्वापि बन्धुतां परस्परं न निभालयन्ति। परस्पर ते किं कुर्वन्ति? इदं वस्तु त्वदीयं वर्तते, इदं वस्तु मदीयं वर्तते। स्वकीय भावनया परकीय भावनया तेषां मनः व्याकुलं भवति। एक ही भावः तन् मनसि न भवति, तद् विलोक्य कभी कभी मनः दुखितं भवति। सः कविः वक्ति केयं शिक्षा को धर्मः कीदृशमिदं नु बन्धुत्वं सत्स्वपि येषु जनाः कल्पन्ते यूयं यूयं वयं वयम्। एवमेव ये तावत् पामराः वर्तन्ते, ये तावत् धनहीनाः वर्तन्ते, ये व्यवस्था विहीनाः वर्तन्ते, तेषां विषये कवेः चिन्तनं भवन्तः पश्यन्तु। होलिका दाहः क्रियते अस्माभिः। होलिकायाः अनलेन किं भवति? यत्र होलिका दाहः प्रवर्तते तत्रैव दीनानां कुटजाः अपि वर्तन्ते। तो कविः विचारयति यत् कदाचित् होलानलेन एतेषां पामराणाम् अर्थात् दीनानां गृहाणि यानि वर्तन्ते तानि कदाचित् न ज्वलेयुः। अतः कवि तान् जनान् तावत् प्रबोधयति। परितोऽपि पामराणां तृणशालिका इमाः, परितोऽपि पामराणां तृणशालिका इमाः, होलानलं समिन्धय बन्धु शनैः शनैः, होलानलं समिन्धय बन्धु शनैः शनैः। अर्थात सर्वत्र पामराणां दीनानां इमाः तृणशालिकाः वर्तन्ते, कुटजाः वर्तन्ते। अतः होलानलं, होल्याः अनलं शनैः शनैः बन्धो समिन्धय ज्वालय इत्यर्थः। पुनश्च इदानीं जनः स्वार्थपरायणो भूत्वा तानपि वञ्चयति ये निरपराधाः वर्तन्ते। तान् जनान् प्रति कवि वदति पक्वै प्रकारान्तरेण तथ्यं प्रकाशयति। पक्वै पतन्त्वपक्वान्यपि नो समं फलानि, पक्वै पतन्त्वपक्वान्यपि नो समं फलानि, शाखां ततो विधूनय बन्धो शनैः शनैः। अर्थात भवन्तः पक्वानि फलानि अभिलषन्ति, किन्तु पक्वैः फलैः शाकम् अपक्वानि फलानि न पतन्तु, अतः बन्धो शाखां शनैः शनैः विधूनय। एवं प्रकारेण कवि प्रतिपादयति। पक्वैः पतन्त्वपक्वान्यपि नो समं फलानि, शाखां ततो विधूनय बन्धो शनैः शनैः। एवमेव अभिराजस्य कवितायाम् अनेके वर्णाः विलसन्ति। लोकमान्यता चिरमान्यता अपि अस्माकं लोकजीवने प्रचलन्ती सदैव भवति। तर्हि चिरमान्यतां कविः निरूपयति। स्फुरति वामनयनं किं भविता। पश्यन्तु चिरमान्यतायाः चित्रं। स्फुरति वामनयनं किं भविता, स्वः स्वमुद्देश्यति नो वा सविता। वामनयनम् अस्माकं स्फुरति। पुरुषस्य वामनयनस्य स्फुरणं यदा भवति तत्र अमङ्गलाय जनाः वदन्ति, ज्योतिषिकाः वदन्ति। एवमेव दक्षिणं नयनं यदा स्फुरति सम्यक् फलति तत्। अतः वामनयनस्य स्फुरणं पुरुषाय सम्यक् नास्ति। तर्हि चिरमान्यतां सः कवि एवं रूपेण प्रतिपादयति। स्फुरति वामनयनं किं भविता, स्वः स्वमुद्देश्यति नो वा सविता। वामनयनं तु स्फुरति, स्वः सविता अर्थात सूर्यः समुद्देश्यति न वा, किं भविष्यति। पुनः
अपरामपि चिरमान्यतां भवन्तः पश्यन्तु। मार्गम अतिक्रामति मार्जारी, बिल्ली रास्ता काट रही है। मार्गम अतिक्रामति मार्जारी पश्य परिद्युर भुवि किम घटिता। पश्य परिद्युः अर्थात स्वः भविष्यति न वा, अहम स्वः दिनम द्रक्ष्यामि न वा, यतो हि मार्गम तु मम अतिक्रामति मार्जारी। मार्गम अतिक्रामति मार्जारी पश्य परिद्युर भुवि किम घटिता। अहम तु निदर्शन रूपेण यदा अभिराजस्य जनवादिन्यः कविताः यदा अहम तावत् स्फोरितवान् तदा द्वित्राः एव कविताः निदर्शन रूपेण स्थापितवान्। एवमेव संवेदनायाः संसारं यदा स्थापितवान् तदा द्वित्राः एव मया स्थापिताः संवेदना संसाराः अभिराजस्य। एवमेव चिरमान्यताः अपि अभिराजस्य काव्ये बहुत्र वर्तते। तर्हि एकं द्विवा एव निदर्शनम् अहं प्रस्तुतवान्। एवमेव भवन्तः तावत् अभिराजस्य संवेदनामयीं दृष्टिं पश्यन्तु। प्राचीनः यः प्रतीकः वर्तते तस्य प्रतीकस्य कियत् गंभीरतापूर्णं प्रयोगं सः करोति। प्राचीने प्रतीके यथा गंभीरार्थस्य उत्पादने सामर्थ्यं वर्तते तादृशम् एव सामर्थ्यं नवीने कथ्ये प्राचीनं प्रतीकम् उपयुज्य प्रकटयति अभिराजः। भवन्तः पश्यन्तु, अत्यन्तं चमत्कारिणीं कवितां तदीयां पश्यन्तु। कर्णपुत्र्याः उदन्तं स्मरन्तः शुचा सन्दिहन्त्येणकाः स्यन्दने स्यन्दने। प्राचीन प्रतीकानाम् अत्र नव प्रयोगः वर्तते। शोधस्य इयमपि एका दिक् भवितुम् अर्हति, यतो हि प्राचीन प्रतीकानां प्रयोगेण अर्थे कीदृशी विक्षिप्तिः आयाति, अर्थे कीदृशी चमत्कारकारिता भवति इति भवन्तः तावत् शोधपत्रे शोधकार्ये वा सम्यक् रूपेण संकलय्य सर्वं कर्तुं प्रभवन्ति। यदा दुष्यन्तः तावत् शकुन्तलां त्यक्तवान् तर्हि सारङ्गरवः सारद्वतः इमौ द्वौ आश्रमं भूयोऽपि निवर्तितवन्तौ। तदा ये जनाः आश्रमस्थाः ये जनाः आसन् तस्याः घटनायाः ज्ञानं ताभ्यामेव सारङ्गरव मिश्र और सारद्वत मिश्र इति पात्राभ्यामेव सर्वे प्राप्तवन्तः। तत्र शकुन्तलायाः बन्धुभूताः आश्रमस्य लताः, आश्रमस्य मृगाः, आश्रमस्य अन्ये जन्तवः आसन्। तर्हि एणकः अर्थात् मृगाः अपि शकुन्तलायाः उदन्तं श्रुतवन्तः। तर्हि अब ते मृगाः इदानीं स्यन्दनेन ये केपि आश्रमम् आयान्ति सर्वान् सन्दिहन्ति। अर्थात् कोऽपि जनः तादृशः न आगच्छेत् यः अस्मान् वञ्चयेत्। भवन्तः तावत् अस्मिन् परिप्रेक्ष्ये एतस्य अर्थस्य अवगतिं कुर्वन्तु। कर्णपुत्र्या उदन्तं स्मरन्तः शुचा सन्दिहन्त्येणकाः स्यन्दने स्यन्दने। इदानीं स्यन्दने स्यन्दने एणकाः मृगाः सन्दिहन्ति। कर्णपुत्र्याः उदन्तं स्मरन्तः शुचा। एतस्मिन् प्रतीके कियत् गाम्भीर्यं वर्तते। कदाचित् कविः प्रतीकान्तरेण तादृशीं दुरवस्थाम् उपस्थापयति यथा कोऽपि जनः स्वकन्यायाः विवाहम् उत्तमेन वरेण साकं करोति, किन्तु तदीय परिवार विषये सम्यक् रूपेण कविः न जानाति। तर्हि कन्यायाः विवाहस्तु जातः, कालान्तरे तां कन्यां यदि कोऽपि वञ्चयति तावत् यौतुकं याचति
यदि यौतुक प्रदाने पितुः सामर्थ्यं न भवति तर्हि कन्यायाः दाहः कदाचित् जायते, कन्या अथवा दाहो न जायते तो भवतु नाम कन्यायाम् अत्याचारो भवति। तर्हि यदा गृहस्य सदस्याः केनापि कारणेन यदि जानन्ति यद् मम कन्यायाः दाहः जातः अथवा मम कन्या सदैव दुर्व्यवहृता जायते अथवा मम कन्यायां तावत् अत्याचारः भवति, तर्हि किं भवति? तदीयं मनः अत्यन्तं दुःखितं भवति। पुनः पिता विचारयति यत् एकस्याः कन्यायाः विवाहस्तु सम्यक् रूपेण कामं न भवत्, किन्तु या अपरा कन्या वर्तते, कन्यसी या कन्या वर्तते, तस्याः विवाहं सम्यक् रूपेण कारयिष्यामि। तस्याः अवस्थायाः अपि चित्रणं भवितुम् अर्हति अस्यां कवितायां। यतोहि कवितायाः एकः स्वरः न भवति, कवितायाः एकः अर्थः न भवति। कर्मपुत्र्याः उदन्तं स्मरन्तः शुचा सन्दिहन्त्येणकाः स्यन्दने स्यन्दने। एवं रूपेण कवि प्राचीन अर्थस्य अपि स्मारणं करोति, स्मारणं कारयति। निशेषच्चिद चंदनम स्तनतटम निर्मिष्ट रागो धरो नेत्रे दूरमनंजने पुलकिता तन्वी तवेयम तनुः इति काव्य प्रकाशे उत्तम काव्यस्य ध्वनि काव्यस्य उदाहरणे इदं पद्यम उदाहृतं वर्तते आचार्येण मम्मटेन। शार्दूल विक्रीडितेन छन्दसा अभिराजः तमेव भावं अत्यंतं सीमितेन शब्देन प्रदर्शयति। सः किं वदति? नैव रागोधरे नो कुचे चंदनम, नैव रागोधरे नो कुचे चंदनम, किन्न प्रीक्षेत सखी हंत दूती मीमाम, किन्नु प्रीक्षेत सखी हंत दूती मीमाम। अभिराजः प्राचीन कवीनामपि यह भावः वर्तते, यह सुंदरः भावः वर्तते, यह चमत्कारकारी भावः वर्तते, तम अपि भावं स्मारयति क्वचित् क्वचित् स्वकवितायाम्। अतः प्राचीन कवीनां कृते श्रद्धा वर्तते अभिराजस्य, तदीय भावस्य कृते श्रद्धा वर्तते, तदीयस्य प्राचीन कवेः भावस्य विस्मरणं न भवेत् एतदर्थमपि सः यत्र कुत्रापि प्रयासं विदत्ते। यथा भवन्तः अत्र दृष्टवन्तः, नैव रागो धरे नो कुचे चंदनम किन्नु पृच्छे सखी हंत दूती मीमाम इत्यस्मिन् वाक्ये भावभूमिः प्राचीना एव वर्तते। पुनश्च अभिराजस्य काव्ये प्राचीना भावभूमिः भूयोपि तावत् आगच्छति। यथा वर्तते एवं वैरी भवति सौहृदम् इति अनुष्टुभा छन्दसा कालिदासेन एतत् पद्यं प्रणीतं वर्तते। अस्य यः भावः वर्तते स एव भावः अनेन कविनापि आश्रितः वर्तते, किन्तु किञ्चित् परिवर्तनेन। अज्ञातहृत् सुवैरी भवति स्मरोत्सवः। इदानीं एतादृशी स्थितिः परिलक्ष्यते समाजे। तर्हि बालिकाः भवन्ति, ताः तावत् यत् कुत्रापि तावत् मनः अर्पयन्ति, कवि ताः निवारयति, कवि विवेक प्रदर्शनाय प्रोत्साहयति। किं वदति? अज्ञातहृत् सुवैरी भवति स्मरोत्सवः। कालिदासस्य भावमेव भूयोपि प्रेषयति प्रतीकान्तरेण नवयुगानुरूपम्। अज्ञातहृत् सुवैरी भवति स्मरोत्सवः हृदयं ततः समर्पय बन्धु शनैः शनैः। एवं प्रकारेण
पुनश्च एकम् अन्यतपि कथ्यं भवन्तः तावत् पश्यन्तु। विहाय श्मशाने न मां निःसरन्ताम्, विहाय श्मशाने न मां निःसरन्ताम् उरस्पन्दते द्यापि मे मंद मंदम। कीदृश संवेदनायाः प्रसारः संसारो वा वर्तते अभिराजस्य। कोऽपि वृद्धः, इदानीं जनाः वृद्धाश्रमं नयन्ति, तर्हि वृद्धः तावत् वदति अत्र वृद्धस्य तादृशस्य वृद्धाश्रमं नियमानस्य जनस्य उक्ति भवतुम् अर्हति अत्र, किन्तु इयम् उक्ति प्रतीकान्तरेण अभिधया न कथिता वर्तते, प्रतीकान्तरेण कविना कथिता वर्तते। इयम् उक्तिः विहाय श्मशाने न मां निःसरन्ताम्, विहाय श्मशाने न मां निःसरन्ताम् उरस्पन्द्यते द्यापि मे मंद मंदम। एतादृश्याः कवितायाः प्रसारः कियत् पर्यन्तं भवितुमर्हति इत्यपि अस्माकं गवेषणायाः तावत् विषयः भवितुमर्हति। पुनश्च कथ्यस्य प्रकाशनं कथं तावत् करणीयं वर्तते इति अभिराज कवितायाः विशेषः गुणः वर्तते इत्यस्मिन् विषयेपि अस्माकं किञ्चित् अनुसन्धानात्मकं कार्यं विधातुं शक्यते। एवं अभिराजस्य तावत् गीतिविधा अत्यन्तं प्रथते। गीतिविधायाः तावत् निरूपणे सः वदति अलङ्कारादयः सर्वे कल्लोला इव चञ्चलाः उद्भवन्ति प्रलीयन्ते सन्ततं गीतसागरे। गीतविधा तादृशी विधा वर्तते यत्र अलङ्कारादयः ये यानि तत्वानि वर्तन्ते तानि कल्लोला इव वारिधौ पतन्ति, गीतसागरे पतन्ति। अतः गीतविधायाम् अस्माकं काव्यशास्त्रस्य अनेके गुणाः स्वतः एव अहमहमिकया परापतन्ति। तो तस्मात् पुनश्च इयं या गीतविधा वर्तते सा अधुना तु अत्यन्तं प्रथते। तस्माद्यतने काव्ये गीतमेव महीयते अमन्दानंद संदोह श्रोतत्वादधि संस्कृतम्। अभिराजस्य कानिचन गीतानि उदाहरण रूपेण प्रस्तौमि। यथा वर्तते गौरवं तदेव येन दुर्गणोऽपि जीयते मानवेन मानवाय बन्धुतानुभूयते यश्चरत्यनारतं स एव विन्दते फलम् यश्च भीत पौरुषो न तस्य जीवनं कलम्। गीते प्रवाह वर्तते। अभिराजस्य गीतस्यैव न कवितायाः अपि गुणः तादृशः गुणः वर्तते पदमैत्री। पदमैत्री यदि कवितायां न भवति तर्हि अत्यन्तं दोषाय। पुनः अरागाय अपि, यतोहि लयः तावत् भंगो भवति, रागः तावत् भंगो भवति। अतः पदमैत्री यदि सम्यक् रूपेण वर्तते तर्हि कवितायाः गाने अत्यन्तं तावत् लयबद्धता आयाति, रागबद्धता अपि समायाति। अतः पश्यन्तु भवन्तः, तत्र उपदेशोऽपि निहितो भवति स्वतः एव। यश्चरत्यनारतं स एव विन्दते फलम्। चरैवेति चरैवेति इत्यस्य भावस्य प्रकाशनं तावत् कृतं वर्तते। यश्चरत्यनारतं स एव विन्दते फलम् यश्च भीत पौरुषो न तस्य जीवनं कलम् यो नुयाति साहसं स एव साधु गीयते यश्च कुब्ज कैतवं स निन्दया विलीयते। एवं प्रकारेण पुनः अन्यदपि गीतं पश्यन्तु। गंगा पुनाति भालं रेवा कटि प्रदेशं वंदे सदा स्वदेशं एतादृशं स्वदेशं। भारतस्य महिमानं कवि वर्णयति। अतः कवि मनसि तावत् स्वदेशम् अवलम्ब्य कीदृशी भावना वर्तते कवि तामपि भावनामपि निजान्तरे भरति। गंगा पुनाति भालं रेवा कटि प्रदेशं
वन्दे सदा स्वदेशम् एतादृशं स्वदेशम् काशी प्रयाग मथुरा विन्ध्याटवी विशालाः द्वारावती सुकाञ्ची विदिशादितीर्थमालाः सम्भूषयन्ति कामम् यस्य प्रशान्तवेषम् वन्दे सदा स्वदेशम् एतादृशं स्वदेशम्। अद साधुरूपेण तावत् पदमैत्री स्थापिता वर्तते, किंच अन्त्यानुप्रासस्य अत्यन्तं तावत् सुखदा योजना कृता वर्तते। एवमेव अन्यामपि गीतिकां पश्यन्तु। मदयति नहिकं सुमधुर रचना, संस्कृतस्य प्रचार प्रसारः कृतः अत्र वर्तते। मदयति नहिकं सुमधुर रचना नवरुचिर पदा मधुमय वचना क्वचिदमरधुनी वधुनोति कलिं विलसति रमणी वतनोति रतिं क्वचिदुन्मादयति विशद वचना मदयति नहिकं सुमधुर रचना। एवमपि एका गीतिः या हि बहुत्र गीयते युवकैः। संस्कृत समाजे अत्यन्तम् आदृता प्रथिता च गीति वर्तते। न मृता म्रियते न मरीष्यति वा न मृता म्रियते न मरीष्यति वा सुरवागमृता सुखदा वरदा द्विषतां नियतिं रचयिष्यति वा न मृता म्रियते न मरीष्यति वा। एवं प्रकारेण कविः स्व अभिनिवेशं गीति विधायां विधत्ते। पुनश्च हिंदी भाषायाः यत् छन्दः वर्तते तस्मिन् छन्दसि अपि अयं गीतिकारः अभिराज राजेन्द्र मिश्रः सम्यक्तया प्रयोगं करोति। यथा वर्तते कुण्डलिया। इदानीं बहुना वक्तुम् ईहे यतोहि समयः तावत् अतिक्रान्तो जायते। एकं द्वयं वा उदाहरणं प्रस्तूय तावत् विरामं विधास्यामि। तावत् कुण्डल्यां भवन्तः पश्यन्तु। नो सुखिनो धरणी तले कथयाम्यहं प्रलप्य सर्वे जीवन्त्यत्र भो यथा तथैव विलप्य न परितोषोऽस्ति धनेन नाप्यर्जित यशसा न गृहण्या नापि सूतेन ततो भणत्यभिराज ईश्वरो न विपत् प्रदाता स्वयं मानवो संतुष्ट स्वापदां विधाता। कीदृशः उपदेशः अत्र कृतः वर्तते। मानवः ईश्वरः विपत् प्रदाता नास्ति कस्मैचित्। मानवः स्वयं असन्तुष्टो भूत्वा स्वापदां विधाता भवति। मानवः एव स्वकष्टस्य विधाता भवति, ईश्वरः तदीयस्य कष्टस्य विधाता न भवति। उपदेशोऽपि वर्तते। प्रवाहः कीदृशः वर्तते। कवितायां सौन्दर्यं कीदृशं वर्तते। प्रलप्य विलप्य धनेन सुतेन प्रदाता विधाता। पुनश्च नो सुखिनो धरणी, आवर्तयामि, नो सुखिनो धरणी तले कथयाम्यहं प्रलप्य सर्वे जीवन्त्यत्र भो यथा तथैव विलप्य। अत्र यत् आगतं वर्तते द्वितीय पादे अर्थात् द्वितीयस्य पादस्य अन्तिमे यथा तथैव विलप्य तस्यैव आवर्तनं तस्यैव आवृत्ति तृतीयस्य पादस्य प्रारम्भे जायति। अयं महिमा वर्तते कुण्डल्या छन्दसः। नो सुखिनो धरणी तले कथयामहं प्रलप्य सर्वे जीवन्त्यत्र भो यथा तथैव विलप्य न परितोषोऽस्ति धनेन नाप्यर्जित यशसा न गृहण्या नापि सूतेन ततो भणत्यभिराज ईश्वरो न विपत् प्रदाता स्वयं मानवः
स्वयं मानवो संतुष्ट स्वापदाम विधाता। एवं अभिराजस्य घनाक्षरिकां भवन्तः एकाम् आस्वादयन्तु, तत्रापि सौन्दर्यं पश्यन्तु। यद्धि पाप पुण्ययोर् विवेक घोरणीमपास्य जीवने दिवानि शस्त्रमैरहो विचीयते। दीयते न समुदाहृदोऽपि नापनीयते, कदापि मात्रयास्पदेन न स्फुटं विगीयते। सन्ततेरपि प्रियं प्रियं च बन्धुबान्धवात् तत्रतोऽधिकं सदा च यन्निधीयते। तद्धनं भरामि भो धनञ्जया भवद्भिरेव नो कथं मृतैः समं यथा सुखं च नीयते। तावत् अत्र तावत् षट्पदाः वर्तन्ते, तत् षट्पदानि अत्र वर्तन्ते। घनाक्षरी वर्तते। घनाक्षरी अर्थात् घनानि सांद्राणि अक्षराणि यस्यां सा घनाक्षरी, सा गीतिका घनाक्षरी। अत्र घनाक्षरी छन्दः वर्तते। एवमेव अभिराजः स्वकवितायां क्वचित् अन्योक्तिम् आश्रयते, क्वचित् कथ्यान्तरं, क्वचित् पर्यायोक्त्यादि अलङ्कारं। विविधा अलङ्काराः काव्यस्य गुणस्तु प्रसादमयः अभिराजस्य वर्तते एव। विविधाः पक्षाः अभिराजस्य कवितायां समापतन्ति। एकमपि पक्षं यदि आश्रित्य शोधकार्यम् अस्माभिः विधीयते तर्हि सम्यक् रूपेण कार्यं भवितुमर्हति, विषयेन साकं न्यायोऽपि भवितुमर्हति। अभिराजः तादृशः कविः वर्तते यो हि अत्यन्तं ख्यातः कविः वर्तते, सम्मानितश्च कविः वर्तते। एतेषां काव्यगुणान् वक्तुं वस्तुतः घण्टात्मकः कालः नालं वर्तते, तथापि किञ्चित् मात्रम् अत्र मया यथामति उपस्थापितं वर्तते। तेन कदाचित् सहृदयाः अनुसन्धातारः तावत् प्रीताः भवन्तु इत्युक्त्वा स्वकीयां वाचम् अत्रैव अवसायामि। मह्यम् अवसरं प्रदत्तवद्भ्यः सर्वेभ्यः धन्यवादान् विज्ञाप्य अत्रैव विरामं विदधामि। जयतु संस्कृतं, जयतु भारत। धन्यवादाः आचार्याः। भवन्तः सम्यक् उपस्थापितवन्तः। राजेन्द्रमित्रः जे द्वित्रा पञ्चशः वा कवयः राजन्ते, तेषु अभिराज राजेन्द्रमिश्रः अन्यतमः भवन्ति। तेषां संस्कृतसाहित्ये याः विधाः वर्तन्ते, तासु सर्वासु विधासु अस्माकं कविः सर्वत्र राजते इत्यत्र नास्ति सन्देहस्य लेशः। भवन्तः सर्वासु विधासु उदाहरणं चित्वा अस्माकं समीपे, अस्माकं सविधे सम्यक्तया व्याख्यातवन्तः। अतः अस्माकं ये शोधछात्राः अत्र सन्नद्धाः सन्ति, ये तावत् मार्गदर्शकाः अत्र उपस्थिताः सन्ति, श्रुतवन्तः, ते कवेः जां कामपि एकां विधाम् आश्रित्य तत्र गवेषणाकार्ये प्रवृत्ताः भविष्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः बहु समयं दत्वा बहु सम्यक् आलोचनं कृत्वा अस्माकं छात्राणाम् उपकाराय भवन्तः अत्र हेतवः अभवन्। इति हेतोः व्यासश्री परिवारपक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च अस्मिन् कार्यक्रमे अस्माभिः सह ये सन्नद्धाः सन्ति, संयोजिताः सन्ति, तेषु अस्माकं रायगंज विश्वविद्यालयस्य विभागीय प्रमुखाः सन्ति, अतनु आढ्य महोदयः, तत्र अम्लान आचार्य महोदयः, बादल देवशर्मा, विश्वनाथ महातो, चंदन माइती, तत्र देवव्रत बेरा अत्र उपस्थितो अस्ति। अस्माकम् आचार्यः सुनेली देई महोदयः, अस्माकं प्रसिद्धाः अलङ्कारिकाः आशुकवयः डॉक्टर सोमनाथ दास महोदयाः अस्माभिः सह सन्नद्धाः सन्ति। फरीदा मोल्ला, काकोली साहा, मौमिता मन्ना, अपि च केरलतः संयोजिताः सन्ति नारायण नम्बूदरी महोदयाः, अपि च मातृकल्पः सावित्री
सत्पथि महोदया अस्माभिः सह संयोजिताः सन्ति। एतदतिरिक्तम् अस्माकं सुब्रत सर्कार आदयः बहवः शोधछात्राः अपि अत्र उपस्थिताः सन्ति। सर्वेषां कृते व्यासश्री परिवार पक्षतः अहं धन्यवादं कृतज्ञतां विदधामि। आगामिनि भानुवासरे यदि अस्माकं कार्यक्रमस्य विषये कापि सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। अस्तु, धन्यवादाः। अस्माकं संयोजकः प्रशान्तकुमार महला महोदय आचार्यः सम्यक्तया एव राजकुमार मिश्र महोदयेन अस्माकं पुरस्तात् गुरुवर्याणां पद्मश्री अभिराज राजेन्द्र मिश्र वर्याणाम् एव कृतिषु गवेषणाधारा कथं स्यात्, कथं छात्राः तेषां कृतिषु स्वकीयं गवेषणं करिष्यन्ति तस्मिन् विषये बहवः मार्गाः आचार्यैः एव प्रदर्शिताः। आगामिनि भानुवासरे पुनश्च पश्यामः। प्रायशः केरलदेशीय अस्माकम् आचार्याः सन्ति, अस्माकं योगायोगः भविष्यति। तत्र केरल राष्ट्रस्य राज्यस्य संस्कृतसाहित्यं प्रति उपदानमिति विषयमुदीकृत्य किञ्चित् व्याख्यानं करिष्यामः। इदानीं तु शान्तिमन्त्र उपस्थापनस्य कालः। राजकुमार मिश्र महोदय अस्माकं मित्रमणयः महान्तः कवयः, तेषां कृते पुनश्च धन्यवादं व्याहरामः। इमे तु कवयः भवन्ति, अलङ्कारिकाः अपि भवन्ति। बहु सुललितकण्ठेन एव गानं कर्तुं भगवती सरस्वती एतेषाम् उपरि आशीर्वादः प्रदत्तः अस्ति। अतः अस्माकं सुनीली देई महोदय, सुनीली शान्तिमन्त्रम् उपस्थापयन्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गे स्तुष्टुवांसस्तनूभिः व्यसेमदेव हितं यदायुः। स्वस्ति स्वस्ति न्यायेन मार्गेण महिं महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनः भवन्तु। ॐ शान्ति अस्तु तर्हि इदानीं विश्वकल्याणाय सर्वे प्रार्थनां कुर्मः। सर्वे उद्घाटयन्तु, अन्म्यूट् कृत्वा प्रार्थनां कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। जयतु भारतं, जयतु संस्कृतं, जयतु अनुसन्धानं, जयतु व्यासायनं। जयतु व्यासायनं। सर्वेभ्यो नमो नमः। पुनर्मिलामः। तिरुपति सोमनाथ गारव अपि